असौन्यासावंशस्तु हीनगिरिवंश ध्वजपटी त्वदीयो निधियः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्तो शिशिरकलनिश्वासगणितः समृद्ध्याय तासां बहिरपि समुक्ता मणिधरः प्रकृत्या रक्ताय तव सुदति दन्तच्छदरुचे प्रवक्ष्ये सादृशम् जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बं प्रतिफलनारागातरुणितुम् तुलामध्यारोढुं कथमिव निर्चेतकलया स्मितज्योत्स्न्याजालं तव वदनचन्द्रस्य पिबता चकोराणामासीत् अतिरसतया चञ्चुजडया अतस्ते सीतांशो अमृतलहरीराम्ररुचयः पिबन्ति स्वच्छन्दम् निशि निशि वृषं काञ्चिकधिया अविश्रान्तं सत्यर्गुणगणकथामेढनजपाः जपा पुष्पक्षाया तव जननि जिह्वाति सा यदग्रासीनाय स्फटिकृदृशदच्छ विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे चित्त्वा दैत्या अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकया तव वदन ताम्बूलकवण विपञ्च्या गायन्ति विविधमपदानं पशुपते स्वयारब्धे वक्तुं चलितशिरसा साधु वचने तदीयै माधुर्यै अवलसितं त्रिकलरवां निजाम्बीडा वाणी निचुलयति चोळेव निवृतम् कराग्रेण स्पष्टं तु हि न गिरिणावतत्पया गिरीशेनोदस्तम् मुहूर्धरपावाकुलतया करक्राहं शङ्खो मुखमुकुरवृन्तं गिरिसुते कथं कारं भ्रूमः तव चुबुकमौपम्यरहितम् भुजाश्लेषा नित्यम् उरदमयि दुःकण्टकवती तव ग्रीवाधत्ते
मुखकमलमालश्रियमियम् स्वतः श्वेताकाला गुरु बहुलजम्बालिमुनिना मृडाशीलालित्यं भवति गणे रेखास्तिस्रौ गतिगमकगीतैकनिपुणे विवाह ज्ञानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविध मधुररागकरभुवः मृणाली मृद्वीना तव भुजलतानां चतसृणा चतुर्भिः सौन्दर्यं सरसि जपव स्फौति वदनैः न केभ्यं सन्त्यस्य प्रथम मधनानन्दकरितो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया